नमो नमः सुप्रभातं भवतां सर्वेषां स्वागतम्। अद्य विदुरनीतिः इति पाठः। विदुरनीतिः उद्योगपर्वणि अध्यायः 33तमः अध्यायः प्रजागरपर्व इति वर्तते। आदौ मङ्गलश्लोकः। ॐ श्री गणेशाय नमः। ॐ श्री सरस्वत्यै नमः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। प्रथमश्लोकः। धृतराष्ट्रविदुरसंवादः इति उच्यते। वैशम्पायन उवाच द्वास्थं प्राह महाप्राज्ञो धृतराष्ट्रो महीपतिः विदुरं द्रष्टुमिच्छामि तमिहानयमाचिरम्। अत्र प्रजागरः इत्युक्ते किम् इति किञ्चित् वक्तुं शक्यते। प्रजागरः इत्युक्ते रात्रौ यदा निद्रां न लभते जागरणं भवति जागरः। प्रजागरः प्रकर्षेण जागरः। अतीव चिन्ता कारणात् चिन्तयानः अथवा चिन्तयाना कश्चित् वा काचित् वा निद्रां न लभते। तत्र किं भवति? कारणानि बहूनि भवन्ति। सामान्यतया दुःखमेव कारणं भवति। किं कर्तव्यं किं न कर्तव्यम् इति मनुष्याणां सन्दिग्धः प्रतिदिनं भवति एव। अत्र सारांशरूपेण नीतिशास्त्रं यत् भवति, नीतिशास्त्रम् अस्माकं किं बोधयति, किं कर्तव्यं किं न कर्तव्यम् इति बोधयति। बहुशः किं भवति, यद् अग्रे अमृतमिव कार्यं भवति तद् परिणामे विषमिव सम्भवति कदाचित्। यदग्रे विषमिव भवति कष्टमिव भवति तद् अनन्तरकाले अमृतमिव मोक्षकारणमिव भवति। तद् आश्चर्यं जीवने अस्माकमपि। अतः नीतिशास्त्रे किं भवति, तत् ज्ञानम् अस्माकं भवति सम्यक्। नाम एतत् करोमि चेत् इदानीं सम्यक् एव भवति, परन्तु अनन्तरकाले मम कष्टानि कति भवन्ति इति ज्ञानं नीतिशास्त्रं बोधयति। धृतराष्ट्रः अपि यदा पाण्डवानां वनप्रवासः भवति तदा आरभ्य दुर्योधन शकुनि कर्ण एतान् राज्ये संस्थाप्य सः पाण्डवानाम् अतीव कष्टान् क्लेशान् अपि श्रुत्वा अपि न किमपि करोति किल सः। अतः सः दोषेण सम्पृष्टः अस्ति इति अत्र ज्ञायते अस्मिन् नीतिशास्त्रे। किमर्थं चेत् सञ्जयः युधिष्ठिरवचनं श्रुत्वा आगच्छति। आगत्य धृतराष्ट्रं वदति, किं किम् अहं वक्ष्यामि श्वः, भवान् सम्यक् न कृतवान् इति गर्हयित्वा इत्युक्ते तर्जयित्वा गच्छति। पाण्डवान् मिलित्वा हस्तिनापुरम् आगच्छति। आगत्य बहु गर्हयित्वा, गर्हणम् इत्युक्ते तर्जनं निन्दाम् इत्यादि कृत्वा धृतराष्ट्रः वदति, युधिष्ठिरः किम् उक्तवान् इति वदति। अहं सभामध्ये श्वः वक्ष्यामि इति वदति। यदा सभामध्ये वक्ष्यामि इति वदति चेत् तदा आरभ्य धृतराष्ट्रस्य भीतिः भवति, किं वक्ष्यति इति चिन्ता भवति। अतीव चिन्ता कारणात् सः किं करोति, तस्य निद्रां न लभते। सः निद्रां न लभते। अतः पृच्छति, विदुरं द्रष्टुमिच्छामि तमिह आनय माचिरम् इति वदति। शीघ्रम् आनय इति वदति। द्वास्थ इत्युक्ते द्वारपालकं प्राह वदति। महाप्राज्ञः धृतराष्ट्रः महीपतिः राजा धृतराष्ट्रः वदति, विदुरं दिदृक्षामि इति वदति। विदुरं द्रष्टुमिच्छामि तं विदुरम् इह आनयतु शीघ्रं। माचिरम् इत्युक्ते शीघ्रं।
प्रहितः दूतः इत्युक्ते प्रेषितः, प्रहितः इत्युक्ते प्रेषितः दूतः धृतराष्ट्रेण, केन प्रेषितः दूतः धृतराष्ट्रेण, क्षत्तारम् अब्रवीत्। विदुरः क्षत्ता इति अपि एकं नाम अस्ति विदुरस्य, क्षत्ता। यथा नेता इति पदस्य नेतारम् इति द्वितीया विभक्ति भवति, तथैव क्षत्ता इति पदस्य क्षत्तारम् इति भवति। क्षत्तारं विदुरम् अब्रवीत्। किम् अब्रवीत्? ईश्वरः त्वाम्, ईश्वरः नाम महाराजः, एषः धृतराष्ट्रः, त्वां हे महाप्राज्ञ विदुर, त्वां महाराजः दिदृक्षति इति वदति। दिदृक्षति इत्युक्ते द्रष्टुमिच्छति। एवमुक्तस्तु विदुरः प्राप्य राजनिवेशनं, राजगृहं धृतराष्ट्रनिवेशनं प्राप्य अब्रवीत् धृतराष्ट्राय, द्वास्थ मां प्रतिवेदय, हे द्वारपालक मां प्रतिवेदय। कस्मै प्रतिवेदय? धृतराष्ट्राय प्रतिवेदय इत्युक्ते अहम् आगतवान् इति वार्तां निवेदयतु धृतराष्ट्राय इति द्वारपालकं वदति। तदा द्वासः किं वदति? हे राजेन्द्र, गच्छति धृतराष्ट्र समीपं गत्वा, हे राजेन्द्र, तव शासनात् विदुरः अयं विदुरः इत्युक्ते एषः विदुरः अनुप्राप्तः, अत्र प्राप्तवान्। हे राजेन्द्र, तव शासनात् अत्र प्राप्तवान् अयं विदुरः, द्रष्टुमिच्छति ते पादौ इत्युक्ते गौरवेण, गौरवभावेन आगच्छति किल विदुरः अपि। ते पादौ, महाराजस्य पादौ द्रष्टुमिच्छति सः विदुरः। अतः भवान् वदतु इदानीं किं करोतु प्रसादि माम्। किं करणीयम् अग्रे, किं करोतु इत्युक्ते विदुरो वा एषः अयम् अहं वा, किं करोतु प्रसादि माम्। प्रसादि इत्युक्ते शासनं, प्रशासनं करोतु इति वदति। तदानीं धृतराष्ट्रः वदति, सः अतीव विदुराय कदा नाम विदुरं मिलामि, कदा नाम ज्ञान किञ्चित् किं कर्तव्यं किं न कर्तव्यम् इति श्रोतुमिच्छामि, किं श्रेयस्करं किं न श्रेयस्करम् इति श्रोतुमिच्छामि इति अतीव विलापं करोति, विह्वलभावं भवति खलु मनः। अतः किं वदति? प्रवेशय महाप्राज्ञं विदुरम् इति वदति। प्रवेशयतु विदुरं महाप्राज्ञं, सः सामान्य प्रज्ञावान् न, महाप्राज्ञ विदुरः, दीर्घदर्शिनम् इति वदति। दीर्घदर्शिनम् इत्युक्ते एतदेव, अग्रे कदाचित् वयं कर्म क्रिया वा कथं भवति इति वयं न जानीमः। दीर्घकालानन्तरं किं परिणामं भवति कर्मणः इति केषाञ्चन जनानामेव ज्ञानं भवति। तेषु एषः विदुरः उत्तमः, महाप्राज्ञः। अहं हि, धृतराष्ट्रः वदति, अहं हि विदुरस्य, अस्य नाम अस्य विदुरस्य न अकल्पः जातु दर्शने इति वदति। इत्युक्ते अकल्पः इत्युक्ते कल्पः इत्युक्ते सिद्धः, कल्पयति इत्युक्ते सिद्धं कारयति, कल्पः इत्युक्ते। अकल्पः इत्युक्ते अहं न सिद्धः। यदि कश्चित् आगच्छति चेत् वयं किं वदामः? अहम् इदानीम् अकल्पः इति वदामः। इत्युक्ते अहं न सिद्धः अस्मि मेलितुं। मेलनार्थं कश्चित् आगच्छति चेत् वयं किं वदामः? अहम् अकल्पः, अथवा स्त्रीलिङ्गपदम् अहम् अकल्पा इति वदामः। इत्युक्ते अहं सिद्धा नास्मि अथवा अहं सिद्धः नास्मि इति सामान्यतया भाषा, संस्कृतभाषा। एषः किं वदति? अहं न अकल्पः इति वदति। इत्युक्ते अहं सर्वदा, विदुरस्य आह्वानं मम समीपे सर्वदा भवति। इत्युक्ते किं? मम दुःखस्य सः निवारणं करोति, ज्ञानस्य उदयं करोति। अतः अहं कदा नाम न अकल्पः दर्शने विदुरस्य, सर्वेषां न, अस्य विदुरस्य दर्शने जातु इत्युक्ते कदाचित् अपि न अकल्पः इति वदति। इत्युक्ते शीघ्रम् आनयतु, किमर्थं द्वारसमीपे किमर्थं सः तिष्ठति इति तत्र इम्पेशन्स् भवति तत्र। इत्युक्ते किमर्थं विलम्बः इति एतादृशभावः अस्ति। बहु उत्तमभावः अस्ति एतत्।
वयं संस्कृतभाषां पठित्वा पठित्वा एतादृश उत्तमभावानां प्रकटनं कथं कुर्मः इत्यपि एतस्य पुराणस्य पठने लाभः अस्ति अस्माकं संस्कृतभाषा लाभः अत्र एषः लाभः अस्ति अत्र अहं हि विदुरस्य अस्य न कल्पो जातु दर्शने दर्शने कदाचित् अपि न अकल्पः इति वदति इदानीं द्वास्त उवाच द्वारपालकः वदति प्रविश्य अन्तःपुरं क्षत्तः इदानीं नेता इति पदस्य नेतः इति सम्बोधना प्रथमविभक्ति माता इति पदस्य मातः पिता इति पदस्य पितः तथैव क्षत्ता इति विदुरस्य नाम अस्ति किल तत्र सम्बोधना प्रथमविभक्ति यथा हे विदुर तथैव हे क्षत्तः इति भवति क्षत्तर्महाराजस्य तथा क्षत्तः प्रविश अन्तःपुरम् इति वदति प्रविशतु अन्तःपुरम् इति वदति महाराजस्य धीमतः न हि ते दर्शने अकल्पः जातु इत्युक्ते कदाचित् अपि महाराजस्य दर्शने ते तव न अकल्पः कदाचित् अपि इत्युक्ते साक्षात् भवान् गन्तुम् इच्छति अत्र मामपि प्रष्टुं न आवश्यकम् इति अर्थः अस्ति इत्युक्ते गच्छतु शीघ्रम् इत्येव अर्थः अस्ति एतत् महाराजस्य दर्शने न हि ते अकल्पः इति कदाचित् जातु इत्युक्ते कदाचित् एतत् कः अब्रवीत् राजा अब्रवीत् हि इत्युक्ते यस्मात् कारणात् राजा अब्रवीत् हि अब्रवीद्धि भवति सन्धिकारणात् राजा अब्रवीद्धि माम् इस्मात् कारणात् राजा अब्रवीत् न हि ते दर्शने अकल्पः तस्मात् कारणात् भवान् शीघ्रं गच्छतु इति अर्थः अस्ति श्लोकस्य अर्थः प्रविश अन्तःपुरं क्षत्तर् महाराजस्य धीमतः न हि ते दर्शने अकल्पो जातु राजा अब्रवीद्धि माम् अग्रे ततः प्रविश्य विदुरो धृतराष्ट्रनिवेशनम् अब्रवीत् प्राञ्जलिर्वाक्यं चिन्तयानं नराधिपम् इदानीं ततः प्रविश्य अन्तःपुरं नाम धृतराष्ट्रनिवेशनं विदुरः किम् अब्रवीत् प्राञ्जलिः इत्युक्ते गौरवभावेन विदुरः प्राञ्जलिः वाक्यम् अब्रवीत् कम् अब्रवीत् वाक्यं नराधिपम् अब्रवीत् कीदृशं नराधिपं चिन्तामग्नं चिन्तयानं इत्युक्ते भवति किल अस्माकमपि दुःखकारणात् चिन्ता अपि भवति किल भीतिकारणात् अपि श्वः किं भविष्यति श्वः किं भविष्यति श्वः भविष्यति किम् इति अपि अस्माकं भवति इदानीं किं वदति विदुरः विदुरोऽहम् अहं विदुरः इति वदति विदुरोऽहं महाप्राज्ञ सम्प्राप्तः तव शासनात् तव शासनात् अत्र अहं प्राप्तः अस्मि विदुरः अहं हे महाप्राज्ञ सम्प्राप्तः तव शासनात् यदि किञ्चन कर्तव्यम् अस्ति चेत् अयम् अस्मि प्रसादि माम् एषः अहम् अस्मि शासनं करोतु इत्युक्ते भवतः सेवा कार्ये अहं सिद्धः अस्मि इति अर्थः अस्ति यदि किञ्चन कर्तव्यम् अस्ति तर्हि अहम् अत्र अस्मि प्रसादि माम् यदि किञ्चन कर्तव्यम् अस्मि अयमस्मि प्रसादि माम् अयं नाम अहम् एषः अयमस्मि प्रसादि माम् इत्युक्ते अयं किङ्करः इत्युक्ते अयं सेवकः किं करोमि किं करवाणि प्रसादि माम् इति अस्ति तदानीं धृतराष्ट्रः वदति हे विदुर इति वदति सञ्जयो विदुर प्राज्ञो गर्हयित्वा च मां गतः अजातशत्रोः श्वो वाक्यं सभामध्ये स वक्ष्यति विदुर हे विदुर सञ्जयः प्राज्ञः इत्युक्ते सः अपि ज्ञानवान् प्रज्ञानवान् अपि मां गर्हयित्वा इत्युक्ते निन्दां कृत्वा निन्दित्वा मां गर्हयित्वा गतः अजातशत्रोः नाम युधिष्ठिरस्य धर्मराजस्य श्वः सभामध्ये
वाक्यम् इत्युक्ते युधिष्ठिरस्य सन्देशं सभामध्ये स वक्ष्यति, परन्तु अहम् इदानीं तत् न जानामि इति वदति। तस्य अद्य कुरुवीरस्य वचः नाम वचनं न विज्ञातं मया। तस्य नाम युधिष्ठिरस्य कुरुवीरस्य, सः अपि कुरुवीरः किल, कुरु डैनास्टी, न विज्ञातं वचो मया। तत् नाम तत् कारणात् तत् मे तन्मे दहति गात्राणि। गात्राणि इत्युक्ते शरीर अङ्गानि, गात्राणि शरीरं तद् दहति इत्युक्ते यथा यदा टेन्शन् भवति तदा तदेव भवति किल, गात्रं दहति इव भवति किल, किं भवति श्वः इति भीतिः भयं गात्रं सर्वं तत् भवति। तद् अकार्षीत् प्रजागरं, तत् अकरोत्, प्रजागरम् अकरोत्। किम् एतत् सर्वं न विज्ञातं मया, तत् तस्मात् कारणात् तदेव कारणमस्ति। किं कारणं मम प्रजागरं प्रजागरः अभवत् इत्युक्ते किं तत् प्रजागरं कारयति अथवा करोति, किं तत् मम प्रजागरं करोति इत्युक्ते एतत् सर्वम् उपरि अस्ति। इदानीम् अत्र प्रश्नः भवति, अत्र किं भवतः अथवा भवत्याः किं तत् प्रजागरं करोति इति प्रश्नः भवति। अकार्षीत् इत्युक्ते अकरोत् अथवा करोति, वर्तमानकाले अकरोत् करोति, भूतकाले अकार्षीत्। तदानीम् उत्तरमस्ति न विज्ञातं युधिष्ठिरस्य वचो मया, न विज्ञातं सभामध्ये स किं वक्ष्यति इति अहं न जानामि। पुनः सञ्जयः माम् अतीव गर्हयित्वा गतः किल, एतानि कारणानि, तत् मम गात्राणि अपि दहति इदानीं। तेन कारणेन किं भवति, तत् कारणं तदेव प्रजागरं करोति। किमर्थं, किं तत् कारणं, तत् किं तत् प्रजागरं करोति इत्युक्ते तत् प्रजागरं करोति इति उत्तरमस्ति। अत्र स्पष्टमिति मन्ये। इदानीं मम जाग्रतः इत्युक्ते अहम् इदानीं जाग्रतः मम दह्यमानस्य श्रेयः यद् अनुपश्यसि तत् ब्रूहि त्वं हि त्वम् इति वदति। यत् श्रेयः अनुपश्यसि, यद् त्वं श्रेयः अनुपश्यसि तत् ब्रूहि त्वं। त्वं हि यस्मात् कारणात्, हि इत्युक्ते यस्मात् कारणात्, त्वं हि नः तात धर्मार्थकुशलः हि असि। अस्माकं हे तात इत्युक्ते प्रियसम्बोधनं, हे तात इत्युक्ते बन्धुः वा पिता वा पिता वा प्रियपुत्रः वा, तत्र तात इति सम्बोधनं भवति, प्रियसम्बोधनम् एतत्। त्वं हि नः तात धर्मार्थकुशलः, कुशलः धर्मविषये वा अर्थविषये वा कुशलः, नाम तस्य कौशल्यं, ज्ञानं, ज्ञानकौशल्यम् अस्ति तस्य, अतः भवान् वदतु इति अस्ति। यतः प्राप्तः सञ्जयः, यस्मात् कालात् प्राप्तः सञ्जयः पाण्डवेभ्यः इत्युक्ते पाण्डवान् प्रति गत्वा पुनः पुनरावर्तनं पुनरागमनं, तत्र पाण्डवेभ्यः प्राप्तः सञ्जयः तस्मात् कालात् न मे यथावत् मनसः प्रशान्तिः। एतदपि उत्तमवाक्यमस्ति। अस्माकं जीवने संस्कृतभाषा भवन्तः सर्वे अपि अध्ययनं कुर्वन्ति किल, भाषायाः। अतः मम मनसः प्रशान्तिः अस्ति वा इति सामान्यवचनम् एतत्, बहु सरलमस्ति संस्कृतम्। अत्र मनसः प्रशान्तिः यथावत्
सामान्यतः इदानीं यथावत् अस्ति अस्माकं सर्वेषामपि मनसः प्रशान्तिः, परन्तु कदाचित् किं भवति, अतीव वेदना भवति, मनः विह्वलं भवति, तदानीं विदुरस्य वाक्यम् उपयोगं करोति। पुनः पुनः पठितव्यं भवति विदुरस्य वाक्यं, यतोहि प्रथमवारं सम्यक् कदाचित् गहनमस्ति किल, ज्ञानगहनमस्ति, अतः सम्यक् अवगन्तुं न शक्यते कदाचित्। अग्रे शृण्मः, पठामः, ज्ञायते एव। तर्हि अत्र वाक्यनिर्माणं पश्यन्तु। न मे मनसः प्रशान्तिः, यथावत् नाम प्रकृति, यथावत् इत्युक्ते यथा प्रकृतिस्वभावं भवति, यथा शान्तस्वरूपमेव प्रकृतिस्वभावं किल। यदि भावाः न अधस्ततः न गच्छन्ति तदा प्रकृतिस्वभावः भवति किल। अप्रकृतिं गच्छति चेत् अप्रशान्तिः भवति, प्रशान्तिः न भवति। प्रकृतिं गच्छन्ति चेत् इन्द्रियाणि वा मनः वा प्रकृतिं गच्छन्ति चेत् प्रशान्तिः भवति, अप्रकृतिं गच्छन्ति चेत् अप्रशान्तः भवति जनः। एवं यथावत् इत्युक्ते यथावत् प्रकृतिस्थितं, प्रकृतिस्थितिः यथा भवति तथा सामान्यस्थितिः यथा भवति तथा नास्ति, यथावत् नास्ति इत्युक्ते यथा पूर्वं तथा नास्ति। सर्वेन्द्रियाणि अप्रकृतिं गतानि। अप्रकृतिम् इत्युक्ते एतदेव, यथावत् न अस्ति, प्रशान्ति प्रकृतिस्वभावं नास्ति, अतः सर्वेन्द्रियाणि अप्रकृतिं गतानि, अप्रकृतिं गतानि इत्युक्ते अप्रशान्ततां। किं वक्ष्यति इति एव, किं वक्ष्यति सञ्जयः इति एव हि इत्युक्ते यस्मात् कारणात् किं वक्ष्यति सञ्जयः मम अद्य प्रचिन्ता। प्रचिन्ता इत्युक्ते सामान्यचिन्ता न, प्रकर्षेण चिन्ता, अतीव चिन्ता इति मम वर्तते। एवं तन्मे ब्रूहि विदुरा त्वं यथावत् मनीषितं सर्वम् अजातशत्रोः, यथा च न स्तात हितं भवेच्च प्रजाश्च सर्वाः सुखिता भवेयुः। हे विदुरा, यथावत् मनीषितं, मनीषितम् इत्युक्ते यत् अभिप्रेति भवान्, यद् अभिप्रायमस्ति कस्य अजातशत्रोः, किं सः कर्तुमिच्छति, किं तस्य दृढभावं, मनीषितम् इत्युक्ते दृढभावं किं तस्य, दृढम् इति कर्तुं किम् इच्छति, युद्धं कर्तुम् इच्छति वा, किञ्चित् राज्यं स्वीकर्तुम् इच्छति वा, क्रुद्धः अस्ति वा। किमर्थं चेत् युधिष्ठिरः अतीव प्रशान्तचित्त मनसः युधिष्ठिर, तस्य तादृशजनः, परन्तु तस्य क्रोधः अस्ति चेत् धृतराष्ट्रः अपि भीतिं प्राप्नोति। सः जानाति यदि युधिष्ठिरस्य क्रोधः भवति चेत् सर्वं नाशनमेव भवति इति धृतराष्ट्रः जानाति। धृतराष्ट्रः यद्यपि सः अन्धः इति मूढः इति चिन्त्यते तथापि तस्यापि बहु ज्ञानमस्ति तस्यापि, परन्तु दुष्टजनानां कृते उपयोगं करोति। इत्युक्ते दुर्योधन, शकुनि, कर्ण एतेषामेव सुखं चिन्तयति, अतः तस्य किञ्चित् दोषयुक्तः भवति। यथा च न ताता हितं भवेत् इत्युक्ते अस्माकं यथा हितं भवेत् तत् वदतु इति वदति। इत्युक्ते कौरवाणामेव चिन्तनं तस्य, सर्वदा सर्वेषां हितं न कथं भवति इति न, तदेव अत्रैव दोषः अस्ति, प्रश्ने एव दोषः अस्ति। इदानीम् अस्य प्रश्नस्य एव दोषः अस्ति इति कथं वक्तुं शक्नुमः वयं। यदि धृतराष्ट्रः पृच्छति चेत् युधिष्ठिरः किम् उक्तवान्, अस्माकं किं हितं भवति इत्युक्ते तत्र भेदकारणं कृतवान् किल। युधिष्ठिरः भिन्नः, अस्माकं मम पुत्राणां श्रेयः हितं कथं भवति इति यदा भेदभावं कृतवान् तत्रैव दोषः अस्ति, परन्तु तत् कथं वक्तुं शक्यते, कष्टं किल। पुरतः जनः दोषं कृत्वा तिष्ठति, भवान् दोषं कृतवान् इति कथं वक्तुं शक्नुमः। अतः
इदानीम् अत्र आरभते विदुरस्य वचनं नीतिशास्त्रम् इत्युक्ते एतावत् पर्यन्तं किञ्चित् भूमिका एतावत् पर्यन्तं ते संवादविषये अत्र नीतिशास्त्रम् आरभते इत्युक्ते विदुरनीतिः इत्युक्ते अत्र एव आरभते प्रथमश्लोकः विदुरनीतिमध्ये अभियुक्तं बलवता दुर्बलं हीनसाधनं हृतस्वं कामिनं चोरम् आविशन्ति प्रजागराः कच्चिदेतैर्महादोषैर्न स्पृष्टोऽसि नराधिप कच्चिच्च परवित्तेषु गृध्यन्न परितप्यसे इति बहु उत्तमश्लोकद्वयम् एतत् अत्र अर्थः अस्ति अर्थविश्लेषणं कृत्वा वयम् अनन्तरं सर्वे मिलित्वा अपि श्लोकद्वयम् उच्चारयामः इदानीम् अर्थं पश्यामः इदानीं प्रजागरः प्रजागराः एतादृश निद्राविहीन भावाः प्रजागराः कम् आविशन्ति इति प्रश्नः अस्ति इदानीं धृतराष्ट्रं प्रजागरः आविशति किल एवमेव अस्मान् सर्वान् अपि कदाचित् प्रजागरः आविशति अस्मान् सर्वान् अपि कदाचित् तत् कदा अथवा कं प्रजागरः आविशति प्रजागराः कम् आविशन्ति इति प्रश्नः अस्ति अत्र उत्तरं वदति विदुरः दुर्बलः यदा भवति तदा बलवान् आगत्य तस्य मारणं वा मारयति वा अथवा पीडयति वा अथवा किमपि बलवान् दुर्बलं हिंसां करोति वा अथवा उत्पाटयति वा विनाशयति वा किमपि करोति चेत् बलवान् तदा बलवान् अत्र आगच्छति इत्युक्ते तस्य निद्रा भवति वा उदाहरणं सुग्रीववाली यदा वाली आगच्छति तदा सुग्रीवस्य निद्रा न भवति किल अथवा सुग्रीव आगच्छति वालिनः निद्रा न भवति किल एवं बलवान् आगच्छति चेत् दुर्बलः तस्य जागरणमेव भवति किल राजा अपि विदेशराजा यदा आक्रमणं करोति बलवान् अस्ति चेत् दुर्बलस्य निद्रा न आगच्छति एवं दुर्बलः अभियुक्तः बलवता यदा भवति तदा तं दुर्बलम् अभियुक्तं बलवता प्रजागरः आविशति इति प्रथमः विषयः इत्युक्ते प्रथम उदाहरणं द्वितीय उदाहरणं हीनसाधनं हृतस्वम् इति द्वितीय उदाहरणं हीनसाधनम् इत्युक्ते साधनविहीनं कस्य स्वस्य स्वम् इत्युक्ते स्वस्य हीनसाधनं यदा हृतः भवति कश्चित् हरति इत्युक्ते साधनम् इत्युक्ते जीवने साधनं भवति अस्माकम् इत्युक्ते ग्रामात् ग्रामं गन्तुम् अश्वः साधनमस्ति चेत् अश्वस्य हरणं भवति चेत् तस्य ओ कथम् अहं गच्छामि अथवा वाहनस्य हृतः वाहनेन वयं गच्छामः ग्रामात् ग्रामं यदि वाहनं हृतं भवति हरति कश्चित् तदानीं किं भवति अस्माकं ओ मम साधनम् इदानीं नास्ति जीवनं कथं करोमि इति प्रजागरः आविश्यति पुनः उद्योगमपि साधनं धनमपि साधनं यदा धनम् अस्माकं धनविहीनं भवति स्वस्य धनं हृतं भवति कश्चित् हरति अस्माकं धनं तदानीमपि उद्योगविनाशं वा किमपि साधनम् अस्माकं जीवने तत् हीनं भवति नाम लुप्तं भवति हृतं भवति स्वस्य अस्माकं तदानीं तं जनं प्रजागरः आविशति इति द्वितीयम् उदाहरणम् अस्ति तृतीयम् उदाहरणं कामिनम् अतीव कामचिन्तनं शारीरकचिन्तनम् अतीव यस्य अथवा यस्याः भवति तदानीं तं जनं प्रजागरः आविशति
इति तृतीयम्। चतुर्थं चोरं प्रजागराः आविशन्ति। किमपि चोरयति नाम रहसि अन्यः न जानीयात् इमपि कार्यं करोति। तदानीम् अन्यः जानाति चेत् कथं मम विनाशं भवति किल इति चतुर्थ उदाहरणम्। एवं चत्वारि वदति। चोरं प्रजागराः आविशन्ति। एते चत्वारः विदुरः वदति एते चत्वारः महादोषाः इति वदति। अतः एतत् सामान्यश्लोकं नास्ति। जीवने एते चत्वारः महादोषाः इति वदति। यदि एते चत्वारः महादोषाः कञ्चित् वा काञ्चित् वा स्पृशति, दोषः स्पृशति चेत् निद्रा आगच्छति वा इति प्रश्नः अस्ति अत्र। अतः वदति कच्चित् नाम होप यू आर नॉट टच्ड बाय एनी ऑफ दिस। कच्चित् न स्पृष्टोसि इति वदति। होप यू आर नॉट टच्ड बाय एनी ऑफ दिस फोर अबव। सो दैट्स हाउ डेंजरस दे आर इति वदति। कच्चिदेतैर्महादोषैः न स्पृष्टोसि नराधिपा इति वदति। प्रथमवाक्यमेव अतीव बलयुक्तम् इत्युक्ते सारयुक्तं वाक्यं वदति विदुरः। कच्चिदेतैः महादोषैः चतुर्भिः एतैः महादोषैः न स्पृष्टोसि, दोषः भवन्तं न स्पृशति किल इति पृच्छति। कच्चित् होप नाट् इति, कच्चित् न इति वेरी गुड सरलं संस्कृतं। कच्चित् न इति वेरी वेरी गुड यूसेज। यू शुड प्रैक्टिस दैट। कच्चित् I hope it didn't worry, like a lot of worry that I hope it didn't happen to you, like that. And then this kachit also is used in many anyatra api upyogam bhavati kachit. Kachit arogyam kushalam asti, kachit covid na sprushati. Like te tadrisham. Kachit is hope not, like that. So that worrisome hope bhavam also is expressed in kachit. So this kachit is a very good word because यदा भरतः वनवासे रामं मेलितुम् आगच्छति प्रथमवारं, तदा रामः अपि एतादृशं भवति। कच्चित् अयोध्यानगरे जनाः सर्वे कुशलिनः सन्ति, कच्चित् राज्यपरिरक्षणं भवति, कच्चित् एतत् कच्चित् कच्चित् इति कच्चित् सर्गः भवति। इत्युक्ते बहूनि वाक्यानि भवन्ति रामस्यापि। कच्चित् कच्चित् सर्गस्य नाम एव कच्चित् सर्गः इति भवति। इत्युक्ते तादृश भावः अस्ति अत्र। कच्चित् पदे बहु भावं निगूढम् अस्ति। अतः संस्कृत संभाषणे, you all are using the Sanskritam language in your vyavahare, so therefore this is a very very good bhava prakatanam. कच्चित् एतैः महादोषैः न स्पृष्टोसि नराधिपा, कच्चिच्च परवित्तेषु गृध्यन् न परितप्यसे। परवित्तेषु, परसत्वं धनं वा किमपि परसत्वं परवित्तं तत्र आशा न भवेत्। गृध्यति इत्युक्ते आशां करोति। परवित्तेषु आशां करोति चेत् तत्र परितापः भवति अनन्तरकाले। यदि स्वस्य स्वधर्मेण यत् आर्जितं तत् भवति चेत् इदानीं सर्वं राज्यम् अश्वमेधयागं कृत्वा पाण्डवाः एव राज्यस्य अभिवृद्धिं कृतवन्तः किल। इदानीं किं कृतवन्तः कौरवाः? तेषाम् एव आर्जितं यत् धनं राज्यं सर्वमस्ति पाण्डवानां, तत् सर्वं ते परवित्तम् अस्ति। तत् सर्वं स्वीकृत्य इदानीं सुखं जीवन्ति किल इदानीं दुर्योधन इत्यादि। अतः तत्रापि परवित्तेषु गृध्यन् एतत् अहं न ददामि इति दुर्योधनस्य अस्ति चेत् तत्र परितापः भवति एव। एवं
तदपि बहु कच्चिच्च परवित्तेषु गृध्यन् न परितप्यसे इति अपि मुख्यमस्ति। एवम् अभियुक्तं बलवता दुर्बलं हीनसाधनं हृतस्वं कामिनं चोरम् आविशन्ति प्रजागराः कच्चिदेतैर्महादोषैः न स्पृष्टोऽसि नराधिपा कच्चिच्च परवित्तेषु गृध्यन्न परितप्यसे इति वाक्यद्वयं वयं मिलित्वा वक्तुं शक्नुमः। अस्तु, प्रथमवाक्यम् अहं वदामि, भवन्तः अनुवदन्तु। अभियुक्तं बलवता दुर्बलं हीनसाधनं हृतस्वं कामिनं चोरम् आविशन्ति प्रजागराः। अभियुक्तं अभियुक्तं बलवता दुर्बलं हीनसाधनं हीनसाधनं हृतस्वं कामिनं चोरमाविशन्ति प्रजागराः। पुनः एकवारम्। अभियुक्तं बलवता दुर्बलं हीनसाधनं हृतस्वं कामिनं चोरमाविशन्ति प्रजागराः। अभियुक्तं बलवता हीनसाधनं हृतस्वं कामिनं चोरमाविशन्ति प्रजागराः। कच्चिदेतैर्महादोषैः स्पृष्टोऽसि नराधिप कच्चिच्च परवित्तेषु गृध्यन्न परितप्यसे। पुनः वदामि। कच्चिदेतैर्महादोषैर्न स्पृष्टोऽसि नराधिप कच्चिच्च परवित्तेषु गृध्यन्न परितप्यसे। कच्चिदेतैर्महादोषैर्नस्पृष्टोऽसि नराधिप कच्चिच्च परवित्तेषु गृध्यन्न परितप्यसे। अत्र कश्चित् नास्ति, कच्चित् अस्ति। पुनः वदामि, भवतां कच्चिदेतैर्महादोषैर्न स्पृष्टोऽसि नराधिप कच्चिच्च परवित्तेषु गृध्यन्न परितप्यसे। कच्चिदेतैर्महादोषैर्नस्पृष्टोऽसि नराधिप कच्चिच्च परवित्तेषु गृध्यन्न परितप्यसे। उत्तमम्, उत्तमं, सम्यक् उक्तवन्तः। एवमस्ति, विदुरस्य प्रथमवाक्यम् एवमस्ति। पश्यन्तु इदानीं धृतराष्ट्रस्य किं भवति पश्यन्तु। इत्युक्ते तस्य भवान् दोषं कृतवान् इति न वदति। किं दोषः, कः दोषः, कः न दोषः, किं साधु किम् असाधु, किं कर्तव्यं किं न कर्तव्यं, किं कुर्मः चेत् अस्माकं हानिः भवति, किं करोति चेत् अस्माकं श्रेयस्करं भवति, एतदेव वदति विदुरः। परन्तु अत्र ज्ञानस्य अतीव सारयुक्तं भवति तस्य, अतीव। यदि एतत् वयं जानीमः तदा जीवने अपि कदाचित् अपि वयं न पतामः, स्थिरं तिष्ठामः। इत्युक्ते पादौ भूमौ स्थिरं तिष्ठतः इति अस्ति, सुखं भवति अपि जीवनम् इति अस्ति। अभियुक्तं बलवता दुर्बलं हीनसाधनं हृतस्वं कामिनं चोरमाविशन्ति प्रजागराः कच्चिदेतैर्महादोषैर्न स्पृष्टोऽसि नराधिप कच्चिच्च परवित्तेषु गृध्यन्न परितप्यसे। तदानीं धृतराष्ट्र उवाच, किं वदति? श्रोतुमिच्छामि ते धर्म्यं परं नैश्रेयसं वचः अस्मिन् अस्मिन् राजर्षिवंशे हि त्वम् एकः प्राज्ञसम्मतः इति वदति। इदानीं त्वं हि यस्मात् कारणात् हि नाम यस्मात् कारणात् त्वम् एकः प्राज्ञसम्मतः। बहवः पण्डिताः सर्वे अपि ओह विदुरः, ओहोहो तस्य वचनम् इति सम्माननं करोति। सर्वे अपि पण्डिताः अपि सम्माननं करोति विदुरस्य। अतः भवान् एकः प्राज्ञसम्मतः। अत्र महाभारते विदुरः, सञ्जयः, युधिष्ठिरः त्रयः एते तेषां ज्ञानं तु अन्ये न अवगच्छन्ति। इदानीं वनवासे वयं किं कुर्मः, किं कर्तव्यं किं न कर्तव्यम् इति युधिष्ठिरः जानाति, परन्तु कदाचित् भीमस्य अपि क्रोधः भवति। भवान् किमर्थम् अत्र युद्धं, क्षत्रियस्य युद्धम् एव किल कार्यं, भवान् युद्धं त्यक्त्वा वनवासे किमर्थम् एवं वृथा कालं व्यापयति? अत्र बलम् अस्ति, ज्ञानम् अस्ति, किमर्थम् आक्रमणं न कृत्वा मम बलं पश्यतु, अर्जुनस्य बलं पश्यतु, वयं मिलित्वा आक्रमणं कृत्वा सर्वान्
मारयामः इति भीमस्यापि बहु क्रोधः भवति, परन्तु अन्ये सामान्यजनाः न अवगच्छन्ति यत् विदुरः चिन्तयति, यत् सञ्जयः चिन्तयति, यत् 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 विदुरः चिन्तयति, सञ्जयः चिन्तयति, यदि युधिष्ठिरः चिन्तयति, सः तत् चिन्तनम् अन्ये न अवगच्छन्ति। किमर्थम् इत्युक्ते तत् सामान्यं नास्ति अवगन्तुम्। अत्रापि तथैव अस्ति, विदुरस्य वचनम् अवगन्तुमपि अतीव सावधानचित्तेन ज्ञातव्यं भवति, यतोहि गहनम् अस्ति अतीव एतत् सर्वम्। श्रोतुमिच्छामि ते धर्म्यं परं नैश्रेयसं वचः। नैश्रेयसं, निश्रेयसम् इत्युक्ते, श्रेयसम् इत्युक्ते यत् हितं भवति तत् श्रेयसम् इति अर्थः अस्ति। श्रेयसम्, श्रेयसं वचनं। निश्रेयसम् इत्युक्ते निश्चयेन श्रेयसं भवति यदस्ति तत् वदतु इति। नैश्रेयसम् इत्युक्ते अतीव निश्चयकरं श्रेयस्करं यत् भवति अतीव, तत् नैश्रेयसं वचनं। न केवलं नैश्रेयसं वचनं, परं नैश्रेयसं वचनं वदतु। न केवलं परं नैश्रेयसं वचनं, धर्मयुक्तं धर्म्यं परं नैश्रेयसं वचनं वदतु। इत्युक्ते परं धर्म्यं नैश्रेयसं वचनं वदतु। श्रोतुमिच्छामि अहम् इति वदति। श्रोतुमिच्छामि तव वचनं। किमर्थं तव वचनं सर्वदा किं भवति? नैश्रेयसं भवति, परं धर्म्यं भवति तव वचनम् इति अर्थः अस्ति। अतः अस्माकमपि लाभः अस्ति। यदा यदा विदुरस्य वचनं शृण्मः तदा तदा अस्माकमपि लाभः अस्ति। अतः एव पुराणेषु यत्र सामान्यजनानाम् अस्माकं लाभः भवति तदेव कार्यं ते कुर्वन्ति। इत्युक्ते व्यासः वा वाल्मीकिः वा। कथा इति कथा इति दृश्यते, परन्तु तत्र सर्वत्र ज्ञानमेव निगूढमस्ति। पुनः कीदृशं ज्ञानं भवति निगूढं? येन अस्माकं दुःखनिवारणं भवति, जीवने स्थिरत्वं जीवने यदा प्राप्नुमः वयं तादृशमेव ज्ञानं भवति इति कारणात् अत्र विदुर उवाच, अस्मिन् राजर्षिवंशे सर्वे अपि पण्डिताः एकं विदुरं राज्ञा इति सम्माननं कुर्वन्ति। अतः अस्मिन् राजर्षिवंशे हि त्वमेकः प्राज्ञसम्मतः, अतः अहं श्रोतुमिच्छामि तव धर्म्यं परं नैश्रेयसं वचः इति वदति। यदा यदा पृच्छति तदा विदुरः वदति, अपृच्छति चेत् न वदति, अपृष्टो विदुरः न वदति। So that is another great quality of Vidura. Yeah, only if asked he will tell. That is the wonder of Vidura. If you don't ask him, he won't tell. So that's his quality. So here Vidura arabhate, vaktam arabhate. Raja lakshana sampannah trailokyasya adipah bhavet प्रेष्यः ते प्रेषितश्चैव धृतराष्ट्र युधिष्ठिरः। हे धृतराष्ट्र, युधिष्ठिरः प्रेष्यः। प्रेष्यः इत्युक्ते सेवकः। प्रेष्यः इत्युक्ते सेवकः। Like for example, when we go to restaurant, server comes, we say go get some water. So he is called प्रेष्यः, सेवकः. So that is how Yudhishthira was there with you. He reminds him. Yudhishthiraha preshyaha te means your servant he was. Parantu samanya servant na raja api saha lakshana raja lakshana sampannaha trailokyasya api adipah bhavet. Ityukte trilokanam api adipah raja bhavitum tasya gunaha santi. Nama dharma yukta gunaha santi tasya sarvam kila. अतः युधिष्ठिरः कीदृशः इति वदति।
he begins with what kind of a person Yudhishthira is. Raja Lakshana Sampannah Trailokyasyapi Adipo Bhavetu Yudhishthiraha Preshyaha Sevakaha, your servant, Preshitaha. You kicked him out. Iti vadati. Preshitaha means you send him to forest. So that kind of a person, you kicked him out, is what he says in the shloka. Raja Lakshana Sampanna Strailokyasadipo Bhavet Preshyahate Preshitaha Chaiva Dhutarashtra Yudhishthiraha. So is this an ordinary thing? This is too much, right? This is not supposed to be. You're not supposed to be doing this. Ataha viparita tarascha. This is too much. It's not to be done. Viparita tarahascha tvam bhagadeye na sammataha. So this is pretty it's pretty powerful for Vidura to say. It is, because these guys, they don't care when they say the truth. They don't see whether it is pleasant or unpleasant. I mean, at times you have to say truth which is pleasant or unpleasant, right? I mean, it is unpleasant, but he says it because that's what he wanted to hear. You tell me, and then he tells it the way it is. Viparita tarascha means you have gone to extremes, he says. You're not supposed to do that, but you went to extremes. And on the top of it, bhagadheye na sammataha means in distributing the bhagaha, raja bhagaha, and giving and prescribing a portion of the kingdom, placing for them also, na sammataha, you didn't agree to that, right? So you did two mistakes. Viparita tarascha, one, bhagadeye na sammataha, archisham prakshayachaiva dharmatma dharma kovidaha. Dharma kovidaha, you know dharma very well. You are dharmatma, bhavan. Parantu viparita taraha. You have acted the way you're not supposed to be acting. Bhagadeye na sammataha. You were not willing to distribute. Perhaps archisham prakshayachaiva. Ityukte andha prayah karanam syat. Bhavan andha iti karanam syat. Athava ज्ञानस्य किञ्चित् क्षयं वा इत्युक्ते न्यूनतां वा अर्चिषां प्रक्षयात् क्षयम् इत्युक्ते किञ्चित् क्षयम् इत्युक्ते किञ्चित् न्यूनं तस्मात् कारणात् वा किमपि कारणात् अर्चिषां प्रक्षयात् चैव इत्युक्ते अन्धकारणात् वा अज्ञानकारणात् वा किमपि कारणात् भवान् किं कृतवान् विपरीततरः आसीत् भवान् भागधेये न सम्मतः यद्यपि भवान् धर्मात्मा धर्मकोविदः यद्यपि राजा धर्मं जानाति तथापि एवं कृतवान् भवान् इति वदति आनृशंस्यात् एतत् नृशंस्यं क्रौर्यम् एतत् यद् भवान् कृतवान् परन्तु युधिष्ठिरः तु आनृशंस्यः इत्युक्ते अक्रूरः धर्मराजे क्रूरं नास्ति अथवा आनृशंस्यात् अनुक्रोशात् अनुक्रोशम् इत्युक्ते दीनभावं भवति किल इदानीं लघुशिशुः रोदति चेत् तत्र किं भवति मातुः अनुक्रोशः भवति मातुः नाम किमर्थं रोदिति इत्युक्ते पातुम् इच्छति वा खादितुम् इच्छति वा क्रीडितुम् इच्छति वा इति मातुः रोदनं कथम् अहम् इदानीं निवारयामि इति अनुक्रोशः भवति अतः युधिष्ठिरस्यापि धर्मराजस्य अनुक्रोशः भवति सर्वदा अनुक्रोशात् अत्र कारणानि वदति आनृशंस्यात् अनुक्रोशात् धर्मात् सत्यात् पराक्रमात् गुरुत्वात् त्वयि संप्रेक्ष्य बहून् क्लेशान् तितिक्षते युधिष्ठिरः इति वदति एवं आनृशंस्यात् अनुक्रोशात् धर्मात् सत्यात् पराक्रमात् गुरुत्वात् इत्युक्ते गौरवभावात् त्वयि संप्रेक्ष्य बहून् क्लेशान् बहूनि कष्टानि
सहनं करोति सः युधिष्ठिरः इति वदति। बहून् क्लेशान् तितिक्षते दुर्योधने सौबले च कर्णे दुःशासने तथा ऐश्वर्यम् आधाय कथं त्वं भूतिमिच्छसि। भूतिः इत्युक्ते प्रोग्रेस् एंड डेवलपमेंट, भूतिः वर्धनं, भूतिः इत्युक्ते नाशः एव भवति। एतादृशजनाः आगच्छन्ति चेत् नाशः एव भवति किल। दुर्योधन सौबल कर्ण एतादृश आगच्छति, दुःशासन आगच्छति। अतः यत् इदानीं भारतदेशे कांग्रेस् इति चिन्तयतु, ते यदि शासने भवन्ति तदा भूतिः कथं भवति किल। ऐश्वर्यं वा राज्यस्य वा भूतिः कथं भवति। यत्र मोदी इत्यादि धर्मराजस्य जनस्य यदा शासनं भवति तदा भारतस्यापि भूतिः भवति किल। अत्रापि तथैव अस्ति। यदि दुर्योधने इत्युक्ते कांग्रेस् जनानां सौबले च कर्णे दुःशासने च तथा यदा ऐश्वर्यं राज्यम् आदाय कथं भवान् भूतिमिच्छसि इत्युक्ते विकासः, प्रोग्रेस् एंड डेवलपमेंट, भूतिः इत्युक्ते विकासः कथम् इति पृच्छति। सो स्ट्रेट फॉरवर्ड क्वेश्चन विदुरः, no mincing words, very powerful also. आत्मज्ञानं समारंभः तितिक्षा धर्मनित्यता वाक्य संयमश्च दानं च नैतेषु एतानि कृत्स्नशः एकस्मात् वृक्षात्। एतत् सर्वं अन्येषु पुस्तकेषु एतत् नास्ति, परन्तु अत्र क्षिप्तमस्ति, चिन्ता नास्ति, अत्र अग्रे गच्छामः। यम् अर्थात् नापकर्षन्ति स वै पंडित उच्यते। अत्र आरभ्य पश्यामः। आत्मज्ञानं समारंभः तितिक्षा धर्मनित्यता एतादृश उत्तमगुण। इदानीं पंडितलक्षणं वदति। इदानीं किं करोति, युधिष्ठिरस्य कष्टानि क्लेशानि अनुभवति एतेषां मूढानां मूढेषु राज्यं संस्थाप्य भवान् कथं भूतुमिच्छति इति उक्त्वा कः पंडितः कः मूढः इति अग्रे वदति। आत्मज्ञान समारंभः तितिक्षा धर्मनित्यता पुनः यम् अर्थात् नापकर्षन्ति स वै पंडित उच्यते। इत्युक्ते उत्तम अर्थं पुरुषार्थं यत् इत्युक्ते तस्मात् न अपकर्षन्ति। आत्मज्ञानं समारम्भात् इति एतादृश गुणाः यदा न अपकर्षन्ति सः पंडितः उच्यते इति एकम्। पुनः द्वितीयमस्ति पंडितलक्षणं निषेवते प्रशस्तानि निन्दितानि न सेवते अनास्तिकः श्रद्धादानः एतत् पंडितलक्षणं। सेवते किं सेवते, निश्चयेन किं सेवते, निषेवते किं, प्रशस्तानि इत्युक्ते उत्तम प्रसिद्धं यत् अस्ति तदेव आचरति। सेवते इत्युक्ते आचरति। निन्दितानि कार्याणि आचरति वा, निन्दितानि कार्याणि न सेवते किल। अतः अनास्तिकः श्रद्धादानः। अनास्तिकः, नास्तिकः न, अनास्तिकः इत्युक्ते शास्त्रे विश्वासः, शास्त्र आचरणं, सः अनास्तिकः। श्रद्धा अपि अस्ति, श्रद्धादानः एतत् पंडितलक्षणम् इति वदति। अत्र स्पष्टं किल। प्रसिद्धानि कार्याणि एव करोति, निन्दितानि कार्याणि न करोति, श्रद्धा भवति, एतत् पंडितलक्षणम् इति। अग्रिमश्लोकं पश्यतु। क्रोधः हर्षः दर्पः ह्रीः स्तम्भः मान्यमानिता यम् अर्थात् न अपकर्षन्ति स वै पंडितः उच्यते। इत्युक्ते सर्वदा अर्थात्, परमार्थात् अथवा अर्थयुक्तं यत् भवति कार्यं तस्मात् न अपकर्षन्ति। एतानि सर्वाणि अपि न अपकर्षन्ति। यं न अपकर्षन्ति इत्युक्ते जनः, सः पंडितः उच्यते इति अस्ति। इत्युक्ते पंडितः सर्वदा स्थिरः भवति, स्थिरचित्तं भवति। क्रोधः आगत्य तं न अपकर्षति इत्युक्ते it won't strike him down, he will be stable. So whether it's good or bad, it will not shake him up.
So that is what is yam arthat na apakarsanti स वै पंडितः उच्यते इत्युक्ते क्रोधः तं नाविशति, हर्षः नाविशति, दर्पः आविशति, ह्रीः अपि न तं पातयति, स्तम्भः इत्युक्ते दर्पः, मान्यमानिता इत्युक्ते स्वाभिमानी इति न भवति पंडितः। यस्य अग्रे यस्य कृत्यं न जानन्ति मंत्रं वा मंत्रितं परे, यस्य कृत्यं न जानन्ति मंत्रं वा मंत्रितं परे कृतमेव अस्य जानन्ति स वै पंडितः उच्यते। यदा यदा कार्यं कृतं भवति तदा तदा एव सर्वे जानन्ति, ओ कार्यं कृतं, कस्य, ओ तस्य, ओ सः पंडितः इति। परन्तु किं कर्तव्यं यदा मन्त्रं इत्युक्ते प्लानिंग, स्ट्राटेजी प्लानिंग, मन्त्रं मन्त्रितं तत्सर्वं न जानन्ति, केवलं कृत्यमेव जानन्ति, कृतम् इत्येव ते जानन्ति, एवमस्ति। पुनः यस्य कृत्यं न विघ्नन्ति, किं शीतं वा उष्णं वा भयं वा प्रीतिः वा रतिः वा न विघ्नन्ति तस्य कार्यं, तं सः पंडितः उच्यते। समृद्धिः असमृद्धिः वा स वै पंडितः उच्यते। इत्युक्ते समृद्धिः वा असमृद्धिर्वा तस्य कृत्यं न विघ्नन्ति, विघ्नाः न भवन्ति, तस्य कार्यं करोति एव सः। यदा कार्यं समाप्तं भवति तदा एव सर्वे जानन्ति, ओ एषः कृतवान् कार्यम् उत्तमम् इति जानन्ति, तत् तादृशः पंडितः इति वदन्ति। यस्य संसारिणी प्रज्ञा धर्मार्थौ अनुवर्तते, संसारिणी प्रज्ञा धर्मार्थौ अनुवर्तते इति। इदानीं धर्म अर्थः कामः इति त्रयं किल, भवन्तः जानन्ति। धर्मार्थौ अनुवर्तते वा कामम् अनुवर्तते वा इति प्रश्नः भवति। पंडितस्य किं किं वृणोति इत्युक्ते किं चिनोति पंडितः, किं वृणीते पंडितः, सर्वदा धर्मार्थमेव वृणीते किल पंडितः, धर्मार्थमेव अनुवर्तते किल। अतः यस्य प्रज्ञा, प्रज्ञा इत्युक्ते ज्ञानं, सर्वत्र सर्वत्र ज्ञानं व्याप्य, इत्युक्ते ज्ञानं सर्वत्र व्याप्य केवलं धर्मार्थमेव अनुवर्तते। यत्र यत्र ज्ञानं व्याप्यते संसारिणी प्रज्ञा धर्मार्थमेव अनुवर्तते। इदानीं कामः अस्ति चेत्, अर्थः अस्ति चेत् तयोः मध्ये किं वृणीते पंडितः, कामं वृणीते वा अर्थं वृणीते वा? कामात् श्रेयः अर्थः एव किल, श्रेयस्करः अर्थः एव किल। अतः कामात् अर्थं वृणीते यः स वै पंडितः उच्यते इति अस्ति। अग्रे यथा शक्ति कर्तुमिच्छति पंडितः, यथा शक्ति चिकीर्षन्ति, यथा शक्ति च कुर्वते, न किंचित अवमन्यन्ते नराः पंडितबुद्धयः। पंडितबुद्धयः नराः ते किं कुर्वन्ति, यथाशक्ति कर्तुम् इच्छन्ति, शक्तिम् अतिक्रम्य कर्तुं किमपि न इच्छन्ति, प्रॉब्लम्स भवति किल शक्तिम् अतिक्रम्य, यथाशक्ति कुर्वते, न किंचित अवमन्यन्ते, अवमानं कदाचित् अपि न कारयन्ति, कुर्वन्ति, तादृश नराः पंडितबुद्धयः इति। क्षिप्रं विजानाति चिरं शृणोति विज्ञाय चार्तं भजते न कामात् न असंपृष्टः उपयुङ्क्ते परार्थे तत् प्रज्ञानं प्रथमं पंडितस्य। क्षिप्रं विजानाति, झटिति ते जानन्ति, परन्तु दीर्घकालं शृण्वन्ति। अति चिरं शृणोति इत्युक्ते अति सावधानेन सहनेन अतीव शृण्वन्ति, सम्यक् शृण्वन्ति, परन्तु झटिति जानन्ति। क्षिप्रं विजानाति चिरं शृणोति, सम्यक् अर्थं विज्ञाय
सम्यक् विज्ञाय विज्ञाय इत्युक्ते सम्यक् ज्ञात्वा कथं ज्ञात्वा क्षिप्रं विजानाति चिरं शृणोति एवं सम्यक् ज्ञात्वा विज्ञाय कामं भजते वा अर्थं भजते वा इति प्रश्नः अस्ति अत्र पुनः पूर्वमपि उक्तं किल कामात् अर्थं वृणीते अत्रापि कामात् अर्थं भजते भजते इत्युक्ते सेवते सेवते वृणीते चिनोति आचरति एतत् सर्वम् अत्र समानार्थकपदानि न असंपृष्टः व्युपयुङ्क्ते कदाचित् अपि व्यवहारे किमपि वदति वा न पृच्छति चेत् अपृष्टः असंपृष्टः संपृष्टः इत्युक्ते सम्यक् पृच्छति चेत् वदति न असंपृष्टः न वदति इति मुख्यमस्ति हि न संपृष्ट व्युपयुङ्क्ते यदा न पृच्छति चेत् सः तदा न वदति परार्थे तत् प्रज्ञानं प्रथमं पण्डितस्य परार्थे परार्थे किमपि न वदति असंपृष्टः पृच्छति चेत् वदति परार्थे तत् प्रज्ञानं प्रथमं पण्डितस्य न अप्राप्यम् अभिवाञ्छन्ति नष्टं नेच्छन्ति शोचितुम् न अप्राप्यम् अभिवाञ्छन्ति नष्टं नेच्छन्ति शोचितुम् यदि अप्राप्यम् अस्ति एतत् न प्राप्यम् इति अस्ति तत् ते अभिवाञ्छन्ति वा अप्राप्यं न अभिवाञ्छन्ति नष्टं यदा नष्टं भवति तदा शोकं कर्तुम् इच्छन्ति वा न नष्टं नेच्छन्ति शोचितुम् एतत् मुख्यमस्ति कदाचित् अप्राप्यमपि जनाः अभिवाञ्छन्ति किल तर्हि नराः पण्डितबुद्धयः अप्राप्यं न अभिवाञ्छन्ति नष्टं नेच्छन्ति शोचितुम् आपत्काले आपत्सु च न मुह्यन्ति इत्युक्ते स्थिराः भवन्ति पण्डितबुद्धयः एतदेव भवति अस्माकमपि विदुरनीति पठनानन्तरम् आपत्कालेषु अस्माकं स्थिरत्वं भवति अत्र विदुरनीति पठनस्य लाभः एवमेव अस्ति आपत्सु च न मुह्यन्ति नराः पण्डितबुद्धयः यदा नष्टं भवति तदा शोचितुमपि नेच्छन्ति विदुरनीति पठित्वा जनाः अपि न अप्राप्यम् अभिवाञ्छति यत् प्राप्यं यत् कर्तव्यं तदेव कुर्वन्ति यत् न कर्तव्यं तत् न कुर्वन्ति इति एव भवति विदुरनीति पठनानन्तरम् एतत् अतीव लाभः अस्ति महालाभः अस्ति एतत् निश्चित्य यः प्रक्रमते नान्तर्वसति कर्मणः अवन्द्यकालो वश्यात्मा स वै पण्डित उच्यते इदानीम् अग्रे प्रक्रमते इत्युक्ते taking that next important step तदेव यः प्रक्रमते कथं निश्चित्य determined एकवारं निश्चयं कृत्वा यः अग्रे प्रक्रमणं करोति यः प्रक्रमते निश्चित्य कर्मणः न अन्तर्वसति इत्युक्ते यदा कर्म भवति तदा कर्म कुर्वन्नेव भवति सर्वदा किञ्चित् विरामं स्वीकरोमि इति अन्तर्वसति वा न अन्तर्वसति किञ्चित् विरामं स्वीकरोमि कार्यम् अतीव अस्ति इति किञ्चित् विरामं स्वीकरोति वा इत्युक्ते न अन्तर्वसति कर्मणः अवन्द्यकालः इत्युक्ते कालस्य नाशनं न करोति इत्युक्ते तत्र कार्यमस्ति परन्तु अहं किञ्चित् काल व्यापयामि इत्युक्ते कालस्य अवन्द्यकालः इत्युक्ते सः तथा न भवति इति अर्थः अस्ति काल doesn't waste time तदेव अवन्द्यकालः वश्यात्मा इत्युक्ते तस्य आत्मा इन्द्रियाणि क्षिप्तं न भवति क्षिप्तं भवति चेत् कर्मसु सावधानचित्तं न भवति फोकस् न भवति किल
तस्य कथं फोकस भवति इत्युक्ते तस्य वश्यात्मा इत्युक्ते मनः इन्द्रियाणि सर्वं तस्य वशीकरणे भवति, अतः सः पंडितः उच्यते इति अस्ति। इट्स वेरी नाइस। निश्चित्य प्रक्रमते न अंतर्वसति कर्मणः, अवन्द्य कालो वश्यात्मा स वै पंडित उच्यते। अग्रे आर्य कर्माणि रज्यन्ते भूति कर्माणि कुर्वते। आर्य कर्माणि इज सेम एज बिफोर, लाइक प्रशस्तानि आचरति, निंदितानि न कुरुते। वेयर वाज इट? प्रशस्तानि, what shloka number is that? I forgot. So ninditani na sevate. Here. Nishevate, prashastani, ninditani na sevate is there, no? So it's the same thing. Prashastani ityukte same thing as here. Arya karmani ityukte arya ityukte pujya. पूज्यः ज्येष्ठः यथा कर्माणि कर्मणि करोति, यथा कर्म करोति, पूज्य कर्म, प्रसिद्ध कर्म। आर्य कर्मणि इज सप्तमी विभक्ति। आर्य कर्मणि एव रतिः भवति। रज्यन्ते इत्युक्ते तत्र ते रमन्ते, ते आनन्दं प्राप्नुवन्ति। पूज्य इत्युक्ते आर्य कर्मणि, excellent works where it is always praised and worshipped. Arya is worshipable, adorable, worshipable. Those types of works only they engage. Bhuti karmani kurvate, always progress and development type of work, not like waste works. It's so beautiful. This sentence is like amazing how etat shrutva vayamapi katham asmakamapi कार्याणि भवितुमर्हति इति अत्र। सो हियर अत्र सप्तमी विभक्ति अस्ति, एतत् द्वितीया विभक्ति अस्ति। एतत् किमर्थमिति चेत् अत्र भूति कर्माणि, कर्म कर्मणि कर्माणि, अतः द्वितीया विभक्ति। भूति कर्माणि कुर्वते इत्युक्ते करोति। आर्य कर्मणि रज्यन्ते इत्युक्ते उत्तम कार्ये आनन्दं प्राप्नुवन्ति ते। सामान्य कार्ये ते वृथा कालम्, अवन्द्यकाल वृथा न कुर्वन्ति। तथा सामान्य कार्येषु आर्य कर्मणि रज्यन्ते, भूति कर्माणि कुर्वते, सर्वदा यत्र भूति कर्म भवति तदेव कुर्वते। हितं च नाभ्यसूयन्ति पंडिता भरतर्षभा। हितं यत् भवति तत्र ते न अभ्यसूयन्ति, न अभ्यसूयन्ति। हितं यत् भवति तत् ते अनादरं न कुर्वन्ति, नाभ्यसूयन्ति। पंडिताः नरर्षभा। न हृष्यति आत्मसम्माने न अवमानेन तप्यते। सम्माननं करोति चेत् हर्षः न भवति, अवमानं करोति चेत् तापः न भवति। इत्युक्ते स्थिरचित्तं भवति। मानापमानयोः तुल्यः इति भगवद्गीतायामपि अस्ति किल। मानापमानयोस्तुल्यः तुल्यः समत्वं योग इति एतत् सर्वम् अत्र अस्ति। न हृष्यति आत्मसम्माने न अवमाने न तप्यते। कथम् अक्षोभ्यः भवति इत्युक्ते कदाचित् गाङ्गः ह्रदः इत्युक्ते विशाल ह्रदः यत्र भवति, यदि गहनं भवति ह्रदः, ते वास्ट एंड डीप लेक, तदा क्षोभः न भवति किल, स्थिरं भवति। विदुरनीत्य ज्ञानमपि तथैव भवति। When we learn Viduragiri, the gahanam, the depth, ज्ञानस्य गहनं यत् भवति, अस्माकं एतादृश ज्ञानं भवति, तत्र स्थिरत्वम् अक्षोभ्यः यथा ह्रदः भवति, तथा गाङ्गो ह्रदयः अक्षोभ्यो भवति, सः पंडितः। इदानीं कः पंडितः इति वयं एतादृशं श्रुत्वा जानीमः। वयं ओ सम्मानन समये अतीव न हृष्यति, सः पंडितः। अवमान समये अतीव तापं न करोति वा, न करोति, सः पंडितः। स्थिरचित्तं भवति, गाङ्गो हृदयो अक्षोभ्यो, यः स पंडितः उच्यते।
अग्रे तत्त्वज्ञः सर्वभूतानां योगज्ञः सर्वकर्मणां सर्वभूतानामपि तत्त्वं जानाति सर्वभूतानामपि तत्त्वं जानाति इत्युक्ते सर्वभूतेषु आत्मानं सर्वभूता इति श्लोकमपि अस्ति किल भगवद्गीता 6th अध्याये अस्ति सर्वभूतस्थम् आत्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः तादृशज्ञानं तत्त्वज्ञः सर्वभूतानां योगज्ञः सर्वकर्मणां ते कर्मसु कौशलं योगः कौशलं समचित्वं समत्वं योग उच्यते एतत् सर्वम् अस्ति किल 3th अध्याये तत् तादृशं सर्वं योगज्ञः सर्वकर्मणां सर्वेषु कर्मसु योगः कथम् इति ज्ञानं यस्य भवति तत् तादृशः पंडितः इति उच्यते तत्त्वज्ञः सर्वभूतानां योगज्ञः सर्वकर्मणाम् उपायज्ञः मनुष्याणां विषये उपायं कथं भवति ज्ञानं तत् कथं भवति इति मनुष्याणाम् उपायज्ञः नरः पंडितः उच्यते तादृश नरः पंडितः उच्यते प्रवृत्तवाक् चित्रकथ ऊहवान् प्रतिभानवान् प्रवृत्तवाक् चित्रकथा ऊहवान् प्रतिभानवान् आशु ग्रंथार्थ वक्ता यह स पंडित उच्यते ग्रंथस्य अर्थं सम्यक् वक्तुं शक्नोति शीघ्रं यदा यदा पृच्छति तदा तदा आशु ग्रंथार्थवक्ता यह स भवति सः पंडितः उच्यते प्रवृत्तवाक् चित्रकथ ऊहवान् प्रतिभानवान् प्रतिभा भवति प्रवृत्तवाक् चित्रकथ ऊहवान् सम्यक् वक्ता इति एव अर्थः अस्ति अत्र प्रवृत्तवाक् इत्युक्ते यथा रामः सम्यक् वदति किल रामः अपि तादृशं तथा अग्रे मनोज्ञ सर्वभूतानां योगज्ञ श्लोकस्य संख्या अस्तु अग्रे अस्ति एतत् अत्र पश्यामः एतत् वयं जानीमः मनोज्ञ सर्वभूतानां योगज्ञ सर्वकर्मणां उपायज्ञ मनुष्याणां स वै पंडितः उच्यते we have seen that यत्र this is not there in some textbooks श्रुतं प्रज्ञानुगं यस्य प्रज्ञा चैव श्रुतानुगा असंभिन्नार्य मर्यादः पंडिताख्यं लभेत सः श्रुतं प्रज्ञानुगं यस्य प्रज्ञा चैव श्रुतानुगा इति अस्ति अत्र तस्य प्रज्ञा अत्र प्रज्ञा अस्ति प्रज्ञा इत्युक्ते तस्य ज्ञानं यत्र यत्र ज्ञानस्य आचरणं भवति तत्र तत्र श्रुतिम् अनुसृत्य श्रुतानुगा श्रुतिम् अनुसृत्य ज्ञानं तस्य भवति प्रज्ञा श्रुतानुगा भवति किल श्रुतमपि यदा यदा शास्त्रं शृणोति शास्त्रं भवति प्रज्ञानुगं भवति शास्त्रं सर्वमपि यथा अहं मम ज्ञानमस्ति तथैव अस्ति किल शास्त्रमिति आश्चर्यं भवति इत्युक्ते पण्डितस्य उभयत्र अपि तस्य इक्वलेंट भवति इक्वलेंस भवति सो शास्त्रं प्रज्ञानुगं भवति प्रज्ञा अनुसारं भवति प्रज्ञा अपि शास्त्रानुसारं भवति इति अर्थः अस्ति so he has that equality so some and those who are not panditas they have the inequality in that sometimes the knowledge does not they don't match with the shastra there will be some places there will be no matching shastram what injunctions plus what that person thinks and does evam this is also very very powerful shrutam prajnanugam yasya prajna chaiva shrutanuga
असम्भिन्नार्यमर्यादः आर्यमर्यादः इत्युक्ते आर्य इत्युक्ते पूज्यकार्याणि पूज्यमर्यादः श्रेष्ठ शिष्ट आचरणम् इति भवति किल तत् आर्यमर्यादः भवति तस्मात् भिन्नः भवति वा एषः जनः आर्यमर्यादः the limits of worshipable and adorable and praiseworthy actions. Is this person different from that? Bhinna arya maryadaha va na. Asambhinna maryadaha. Itukte sambhinna maryadaha eva. Nama asambhinna maryadaha eva. Itukte arya maryadameva palayati bhinnam na karoti tata. Ataha असंभिन्नार्य मर्यादः पंडिताख्यां लभेत सः इति अग्रे अश्रुतश्च समुन्नद्धः हो एतावत् पर्यन्तं पंडितः इति उक्तं किल इदानीं मूढः कः इति वदति इदानीम् अत्र आरभ्य मूढः कः एतावत् पर्यन्तं पंडितः इत्युक्ते कः इति स्पष्टम् इदानीं मूढः कः इत्युक्ते अश्रुतश्च इत्युक्ते शास्त्रज्ञानं नास्ति समुन्नद्धः इत्युक्ते सः किं करोति ओ अहमेव सर्वज्ञानी इति शिरः शरीरम् उपरि कृत्वा वक्षस्थलमपि उपरि कृत्वा समुन्नद्धः भवति इत्युक्ते गर्वं मदम् अहङ्कारम् एतत् सर्वं भवति परन्तु वस्तुतया शास्त्रज्ञानम् अस्ति वा अश्रुतश्च सम्यक् ज्ञानं नास्ति परन्तु समुन्नद्धः भवति इत्युक्ते अतीव उन्नद्धः भवति इत्युक्ते puffed up puff unnadda is like that so much puffed up like how can people get puffed up like ballooned up like that like ahankarah madah garvam ahameva unnatah mama dhanam pashyatu mama bhavanam pashyatu mama mitrani pashyatu mama tatsarvam tadrisha samunnaddah that is what they do. So that is the type of individual is what is पुनः तादृश जनः मूढः इति फर्स्ट कैटेगरी सेकंड कैटेगरी दरिद्रश्च महामनाः वस्तुतया दरिद्रः अस्ति परन्तु महामनाः किं करोति अहम् एतत् कर्तुम् इच्छामि अहम् एतत् कर्तुम् इच्छामि अहम् एतत् कर्तुम् इच्छामि अहं बृहत् कार्यं कर्तुम् इच्छामि यदि अहं लॉटरी पश्यामि लॉटरी विन्दामि if I get lottery I will do this इति लिस्ट करोति सः महामनाः इति भवति दरिद्रश्च वस्तुतया दरिद्रः परन्तु महामनाः he makes a list of things to do they are never ending so that is impossible no so that type of person is called moodah so I mean so what else you want to hear from Vidraniti like see how he strikes it like the way that distinction between Pandita Moodaha how he strikes it you have to see it how Vidraniti is so powerful like there are people like this we see them so ashrutascha samunnaddah daridrascha mahamanaha artanscha akarmana pripsuhu moodaha ityuchyate budaihi this is again beautiful the third one artanscha akarmana pripsuhu arthan ityukte he wants to get all accomplishments akarmana without doing anything prepsuhu means ichchati ipsati is ichchati prepsuhu means tatha yah ichchati sah prepsuhu iti like mukshuhu moktum ichchati prepsuhu praptum ichchati artasha katam praptum ichchati akarmana how can one get accomplishments without making effort so that is what Mooda does he thinks he's so smart that akarmana eva arthan sarvan praptum ichchami iti Mooda chintayati
that is that a good thing? It's not. So 3 he said in this shloka, very, very powerful, simple also. Ashrutascha samonaddaha. Do not have enough intellect or jnanam or resources, but then thinks too much of puffed up. Samudaha uchyate. Ashrutascha samonaddaha. Daridrascha mahamanaha. Vasutaya dhanam kimapi nasti. Parantu sarvani karyani ahameva karomi iti chintayati. Bahuni karyani. Prashasta karyani. Arthanscha ichchati. Parantu katam praptam ichchati akarmana. Lottery is the best way for me. They're like that. Arthasha karmana prepsuhu moodaha ityuchyate budaihi. Budaha etadrisha janam moodaha iti vadanti. Swamartham yaha parityajya parartham anutishthati. Mithyacharati mitrarte yascha moodasa uchyate. Swamartham parityajati parartham anutishthati. Swamartham yat mukhyamasti tat karaniyam kila. Parartham katam anutishthati. Mithyacharati. Mitrarthe mithyacharati. Mitram yada bhavati tasyarthe kadapi vachanapalanam na karoti. Mitrarthe vachanapalanam na karoti. Mithyacharati mitrarthe yascha moodaha sa uchyate. Yaha moodaha bhavati saha uchyate. Swamartham yaha parityajya parartham anutishthati. Akaman kamayati yas kamayan kamayanan parityajet iti vad. Idanim akaman yah kamayati ityukte yat na kartavyam tat kartum icchati. Akaryani kamayati. Nama akaman kamayati yaha yat yat कामयानान् भवति तान् सर्वान् परित्यजति. यत् कर्तव्यं तत् परित्यजति, यत् न कर्तव्यं तत् इच्छति. सः मूढः इति उच्यते. आश्चर्यं किल यत् कथं वदति विदुरः. बलवन्तं च यद्वेष्टि. बलवान् वा बलवती वा यः कश्चित् काचित् वा भवति तादृशजनं द्वेषं करोति मूढः. तथा द्वेषं करोति चेत् स्वस्य नाशः भवति इति न जानाति मूढः. एतत् त्रयमस्ति अत्र. अकामान् कामयति यः कामयानान् परित्यजेत् बलवन्तं च यो द्वेष्टि तम् आहुर्मूढचेतसम्. आहा, कथं विदुरः वदति इति आश्चर्यम्. अमित्रं कुरुते मित्रं मित्रं द्वेष्टि हिनस्ति च कर्मचारभते दुष्टं तम् आहुर्मूढचेतसम्. अमित्रम इत्युक्ते शत्रुं मित्रमिव आचरति. अमित्रं कुरुते मित्रं, परन्तु यत्र मित्रं भवति मित्रं द्वेष्टि द्वेषं करोति. हिनस्ति अपि इत्युक्ते नाशयति अपि. स्वस्य मित्रं द्वेषं करोति, नाशयति, सर्वं करोति, परन्तु शत्रुं आहा भवान् एव मित्रम् इति कारयति. एतादृशजनः मूढः इति वदति. कर्म च आरभते दुष्टं. दुष्टकार्यम् आरम्भं करोति मूढः. एवं अमित्रं कुरुते मित्रं मित्रं द्वेष्टि हिनस्ति च कर्मचारभते दुष्टं तम् आहुर्मूढचेतसम् इति मूढस्य लक्षणम् अग्रे इतोपि वक्ष्यति. एतावत् पर्यन्तं पण्डितलक्षणं सर्वं श्रुतवन्तः, मूढलक्षणं किञ्चित् श्रुतवन्तः. अग्रिम वर्गे वयं मूढलक्षणम् इतोपि अग्रे पश्यामः. तावत् पर्यन्तं मंगलश्लोकेन ओम सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्. ओम शान्तिः शान्तिः शान्तिः. हरि ओम. नमो नमः. हरि ओम. नमो नमः. धन्यवादः महोदय. हरि ओम. नमो नमः. धन्यवादः महोदय. धन्यवादः.